श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीत विक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेवच जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानन्दगोविन्द विष्णुवेङ्कटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैवशिखामणिः एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीत विक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेवच जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानन्दगोविन्द विष्णुवेङ्कटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैवशिखामणिः एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीत विक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेवच जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानन्दगोविन्द विष्णुवेङ्कटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैवशिखामणिः एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीत विक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेवच जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव
नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रिपर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रिपर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रिपर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य
भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे
भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः। श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः। श्रीरामो रामभद्रस्य भवबन्धकमोचकः। भूतावासे गिरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः। सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः। त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते। राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः। श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः। श्रीरामो रामभद्रस्य भवबन्धकमोचकः। भूतावासे गिरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः। सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः। त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते। राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः। श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः। श्रीरामो रामभद्रस्य भवबन्धकमोचकः। भूतावासे गिरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः। सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः। त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते। राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविंदो गोपते
कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैवशिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रिपर्वतिरेवच्च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैवशिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रिपर्वतिरेवच्च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैवशिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम्। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रिपर्वतिरेवच्च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तु ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां
भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल्लः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल्लः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल्लः गोविंदो गोपते कृष्णा केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते
राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूत सर्प पिशाचादि भयं नास्ति कदाचन। श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीत विक्रमः संकर्षणो निरुद्धस्य शेषाद्रि पर्वतिरेव च जनार्दनः पद्मनामो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपते कृष्ण केशवो गरुडध्वजा वराहो वामनश्चैव नारायण अधोक्षजा श्रीधरः पुंडरीकाक्षः सर्वदैव वस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयत्कृतभयनाशनः श्रीरामो रामभद्रस्य भवबन्धकमोचकः भूतावासे गीरावासः श्रीनिवासः श्रियपतेः अच्युतानंद गोविंद विष्णु वेंकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदैव शिखामणि एतदं कीर्तितं यस्य विष्णोरवमीत तेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठित घोरे संग्रामे रिपुसंकटे भूत सर्प पिशाचादि भयं नास्ति कदाचन। अपुत्रो ते लभते पुत्रान् निर्धनो धनभावेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यददिष्टं लोके तत्प्राप्त न संशयः ऐश्वर्यं राजसन्मानं भुक्तिं मुक्तिं फलप्रदं विष्णुलोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यं प्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दत्वक्त्या वैकुण्ठमुत्तम स्वामी पुष्करणे तीरे रमय्या सह मोदते कल्याण अद्भुत गात्राय कामितार्थप्रदायिने श्रीमद्वेंकटनाथाय श्रीनिवासाय ते नमः।